Namaste, dear friends and readers. Happy Makara Sankranti to all of you. On this auspicious day, let us recite the Dwadasharya Surya Stutihi that was sung by Samba. Udyannadya vivasvanarohannuttaram divam devaha हृद्रोगं मम सूर्यो हरिमाणं चाशुनाशयतु निमिषार्धेनैकेन द्वे च शते द्वे सहस्रे द्वे क्रममाणयोजनानां नमोऽस्तु ते नलिननाथाय कर्मज्ञानखदशकं मनश्च जीव इति विश्वसर्गाय द्वादशधायो विचरति स द्वादशमूर्तिरस्तु मोदाय त्वं हि यजुर्सामः त्वमागमस्त्वं वषट्कारः त्वं विश्वं त्वं हंसः त्वं भानो परमहंसश्च शिवरूपाज्ञानमहं त्वत्तो मुक्तिं जनार्दनाकारात् शिखिरूपादैश्वर्यं त्वत्तश्चारोग्यमिच्छामि त्वचि दोषा दृशि दोषाः हृदि दोषा येऽखिलेन्द्रियज दोषाः तान् पूषा हतदोषः किञ्चिद्रोषाग्निना दहतु धर्मार्थकाममोक्षप्रतिरोधान् उग्रतापवेगकरान् बन्दीकृतेन्द्रियगणान् गदान् विखण्डयतु चण्डांशुः येन विनेदं तिमिरं जगदेत्यग्रसति चराचरमखिलम् धृतबोधं तं नलिनीभर्तारं हर्तारमापदामीडे यस्य सहस्राभीषोरभीषु लेशो हिमांशुबिम्बगतः भासयति नक्तमखिलं भेदयतु विपद्गणानरुणः तिमिरमिव नेत्रतिमिरं पटलमिवाशेषरोगपटलं नः काशमिवाधिनिकायं कालपितारोगयुक्ततां हरतात् वाताश्मरीगदार्श्च त्वग्दोषमहोदरप्रमेहांश्च ग्रहणी बगन्धराख्या महतीस्त्वं मेरुजोहंसि त्वं माता त्वं शरणं त्वं धाता त्वं धनं त्वमाचार्यः त्वं त्राता त्वं हर्ता विपदाम् अर्कप्रसीद मम भानो इत्यार्या द्वादशकं साम्बस्य पुरो नभस्थलात् पतितं पठतां भाग्यसमृद्धिः समस्तरोगक्षयश्च स्यात्।